नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीं गुरुरेव गतिः गुरुमेव भजे गुरुनैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो ॐ नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायप्रवर्तकेभ्यः नमो मुनिभ्यः नमो महद्भ्यः नमो गुरुभ्यः। सर्वादीनि सर्वनामानि इति सर्वनामसंज्ञाविधायकं सूत्रम् इति सर्वनामसंज्ञाविधायकं संज्ञासूत्रम्। सर्वादीनि शब्दस्वरूपानि सर्वनामसंज्ञानि स्युः इति सूत्रार्थः। सर्वविश्व उभय डतर डतमा अन्य अन्यतर इतर त्वत् त्व नेम सम सिम इत्यादयः 35 सर्वादयः सन्ति। तत्र वयं सर्वशब्दस्य प्रक्रियां ज्ञात्वा वयं तत्र सर्वनामसंज्ञा यदि भवति चेत् पञ्चसु स्थलेषु तत्र व्यत्यासः अस्ति इति ज्ञातवन्तः। तदनन्तरम् उभशब्दस्य विषये उभशब्दः नित्यं द्विवचनान्तः इति अस्माभिः तत्र मूले पठितम्। नित्यं द्विवचनान्तः इत्युक्ते कथं तस्य रूपम् इत्युक्ते उभौ उभाभ्याम् उभयोः इति उत्तरम् आगतं। तत्र मूले अपि अस्ति। इदानीं प्रश्नः एवं समभवत्, अत्र सर्वनाम निमित्तकार्याणि एकवचने बहुवचने एव स्तः, तत्रैव सन्ति सर्वनामनिमित्तकार्याणि। अतः अस्माभिः उभशब्दस्तु नित्यं द्विवचनान्तः, तस्य किमर्थं सर्वनामगणे पाठः इति प्रश्नः। तदा उच्यते, तत्र मूलकारेणैव उच्यते, तस्य इह पाठः अकजर्थः। इदानीं सर्वनामसंज्ञा किमर्थं? सर्वनामकार्याणि सर्वनामसंज्ञानिमित्तकार्याणि बहूनि सन्ति। तत्र अव्ययसर्वनाम्नाम् अकच् प्राक् टेः इति एकं सूत्रं विद्यते। तत्तु पञ्चमाध्याये तृतीयपादे अस्ति। पञ्चमाध्यायस्य तृतीयपादे एतत् सूत्रं किम् उच्यते इत्युक्ते, अकच् इति प्रत्ययः टेः, टी नाम टिसंज्ञा अस्ति। टेः इत्युक्ते टेः अन्त्यवर्णात् प्राक् टेः इत्युक्ते अन्त्यवर्णात् प्राक् अकच् प्रत्ययः भवति। अकच् इत्यत्र चकारस्य इत्संज्ञा अक् इति प्रत्ययः। एवम् उभ इत्यस्य मध्ये अक् इति प्रत्ययः भवति। एवम् उभक इति प्रातिपदिकसिद्धिः। एवम् अकच् प्राप्त्यर्थम् अत्र सर्वनामगणे उभशब्दस्य पाठः। न तु जशस्सी वा आमी सर्वनाम्नः सुट् सर्वनाम्नस्मै न्यसिज्ञोः स्मात्स्मिनौ एतानि सूत्राणि अत्र न भवन्ति। तथापि अत्र किमर्थं पाठः इत्युक्ते, तस्य यः पाठः अकजर्थः इति मूलकारः स्वयं वदति। अनन्तरम् उभयशब्दस्य विषये वयं प्रविष्टवन्तः। उभयशब्दस्य द्विवचनं नास्ति। डतरडतमौ प्रत्ययो। उभयशब्दस्य द्विवचनं नास्ति। उभयशब्दस्य तर्हि निष्पत्तिः उभौ अवयवौ यस्य अवयविनः सः उभयः। उभयः मणिः इति अस्ति। मणिः अस्ति एकस्मिन् स्फटिकमणिः अस्ति। चिन्तयतु, स्फटिकमणिः वा मरकतमणिः वा यत्किमपि अस्ति, यदि एकत्र एकः वर्णः अस्ति, मणेः एकस्मिन् भागे एकः वर्णः अस्ति, अपरस्मिन् भागे एकः वर्णः अस्ति चेत् उभयो मणिः इति प्रयोगः अस्ति। एवम् उभयो मणिः इति प्रयोगः तत्र क्रियते। उभयः मणिः
एवम् एतादृशप्रयोगाः महाभाष्यकारः वदति। इदानीं उभयशब्दस्य उभयशब्दस्य द्विवचनं नास्ति इति कैयटः वदति। कैयटः महाभाष्यस्य व्याख्यानकर्ता। डतरडतमौ उभयशब्दस्य रूपाणि तर्हि कथं भवन्ति? उभयः, उभये, एवम् उभयस्मै, उभयस्मात्, उभयस्य, उभयस्मिन् सर्वशब्दवत् भवति, द्विवचनं नास्ति। डतरडतमौ प्रत्ययौ, प्रत्ययग्रहणे तदन्तग्रहणम् इति तदन्ताग्राह्याः। इदानीं डतरडतमौ प्रत्ययौ, इदानीं सर्वादिगणे वयं स्मः। सर्वादीनि सर्वनामानि, सर्वविश्व उभ उभय डतरडतम, डतरडतमौ प्रत्ययौ स्तः। तर्हि प्रत्ययस्य पाठः सर्वादिगणे किमर्थम् इति प्रश्नः। तत्र एवम् उच्यते, एतौ यद्यपि प्रत्ययौ, एते अत्र प्रत्ययनिर्देशेन प्रत्ययान्ताः ग्राह्याः इति सूच्यते। किमर्थम् इत्युक्ते, इदानीं प्रथमम् अस्माभिः डतरडतमौ प्रत्ययौ केन सूत्रेण सिद्ध्यति इति पश्यामः। कियत् तदो निर्धारणे द्वयोरेकस्य डतरच् इति सूत्रम् अस्ति। तत्र डतरच् इति प्रत्ययः अस्ति। एवमेव डतमच् इति प्रत्ययः अस्ति। एकाच्च प्राचाम् इत्यपि सूत्रमस्ति। एवं किं शब्दस्य, यद् शब्दस्य, तद् शब्दस्य, एकशब्दस्य, किं, तद्, यद्, एक, एतेषां डतरडतमौ प्रत्ययौ भवतः। तर्हि किं शब्दस्य डतरडतम इत्युक्ते कतरकतम इति अभवत्। यद् शब्दस्य डतरडतम यतरयतम इति अभवत्। एवं तद् शब्दस्य ततरततम इति अभवत्। एकशब्दस्य एकतर एकतम इति अभवत्। सर्वादिगणे डतरडतम प्रत्यय पाठात् अस्माभिः अष्टौ शब्दाः ग्राह्याः। किमर्थं, कथं ज्ञायते इत्युक्ते, न केवला प्रकृतिः प्रयोक्तव्या, न केवलः प्रत्ययः। अस्माभिः प्रकृतेः अपि केवलप्रकृतेः प्रयोगः, राम, कृष्ण, सर्व इत्यादि प्रयोगः नास्ति। प्रकृतीनां प्रयोगः केवलप्रकृतीनां प्रयोगः नास्ति लोके। केवलप्रत्ययानां प्रयोगः अपि नास्ति। अतः प्रत्ययग्रहणे तदन्तग्रहणम् इति एका परिभाषा विद्यते। परिभाषा नाम अनियमे नियमकारिणी परिभाषा। यदा नियमः नास्ति तदा परिभाषा नियमं वदति। परिभाषाणां तत्र कुत्र अस्ति इत्युक्ते, परिभाषेन्दुशेखरः इति ग्रन्थः अस्ति। परिभाषेन्दुशेखरः इति नागेशभट्टस्य ग्रन्थः। नागेशभट्टः परिभाषेन्दुशेखरः इति ग्रन्थं रचितवान्। ततः पूर्वमपि परिभाषाः आसन्, परन्तु एषः परिभाषेन्दुशेखरः इति एकं ग्रन्थं रचितवान्। तेन पाणिनिना अत्र ज्ञाप्यरूपकेण उक्ताः परिभाषाः स्वीक्रियन्ते, वाचनिकपरिभाषाः स्वीक्रियन्ते। इत्युक्ते किम्? अत्र परिभाषा नाम किम्? अनियमे नियमकारिणी परिभाषा। इदानीं डतरडतमौ प्रत्ययौ सर्वादिगणे पठितः। इदानीं प्रत्ययग्रहणे तदन्ताः ग्राह्याः इति कथं ज्ञातम् इत्युक्ते, एकः नियमः अस्ति। नियमः कुत्र अस्ति? परिभाषा अस्ति। परिभाषायाः उल्लेखः कुत्र इत्युक्ते परिभाषेन्दुशेखर इति ग्रन्थे अस्ति। एषा परिभाषा पाणिना उक्तपरिभाषा वा इति प्रश्नः। तदा उच्यते परिभाषाः बहुविधाः भवन्ति।
केचित् पाणिनिः महाभाष्यकारः पाणिनिः उत वररुचिः उत पतञ्जलिः स्वयं महाभाष्यग्रन्थे परिभाषाणाम् उल्लेखनं कृतवन्तः। एताः परिभाषाः वाचनिकी परिभाषाः भवन्ति। वाचनिकी इत्युक्ते they have outrightly declared that this is a rule which we have to follow. Such rules are called as vachaniki paribhasha. Outwardly, vocally said. They have been vocally told by Patanjali or Vararuchi or Panini, mostly by Bhashyakara. Now, there are other paribhashas which is understood by Panini's method of composing the sutras, method or the words which he has used. Based on that, there may be some paribhashas which Panini wants to indicate. Those are called as Jnapaka paribhasha. That is, they are not directly told that this paribhasha exists, but they are told that these paribhashas are Jnapaka. Panini wants you to remember that such a thing exists. So these are Jnapaka paribhashas. इदानीं प्रत्ययग्रहणे तदन्तग्रहणम् इति एका परिभाषा विद्यते। प्रत्ययग्रहणपरिभाषा इति तस्य नाम। किं यद् तद् एक इति एतेषु शब्देषु डतरडतमौ प्रत्ययौ भवतः एते तदा अष्टौ शब्दाः आगच्छन्ति। इदानीम् अस्माभिः डतरडतमौ प्रत्ययौ इति सर्वादिगणे प्रत्ययौ पठितौ तत्र प्रत्ययान्त शब्दाः ग्राह्याः इति उक्तम्। एतावत् पर्यन्तं किमपि सन्देहः अस्ति वा? महादेवन महोदय अवगतम्। सुजाता भगिनी सुजाता भगिनी अवगतं वा? हरि ओम् जी। हाँ बहु शब्दं। हरि ओम्। हाँ बहु हरि ओम्। हाँ आं जी, बहु स्पष्टमिति वक्तुं न शक्नोमि, किन्तु बहु टेक्निकल् विषयः अस्ति, किञ्चित् कष्टमेव अस्ति। जी सम्यक् न श्रूयते जी, बहु शब्दं बैकग्रौण्ड् नाइस् अधिकमस्ति। डतरडतमौ प्रत्ययौ स्तः। प्रत्ययौ तु सर्वादिगणे पठितौ। प्रत्ययौ किमर्थं पठितौ इत्युक्ते प्रत्ययग्रहणेन तदन्ताः ग्राह्याः। कथं ज्ञातं भवद्भिः इत्युक्ते नियमः अस्ति। नियमः कुत्र अस्ति? यत्र नियमः नास्ति तत्र नियमः क्रियते। सा अनियमे नियमकारिणी परिभाषा इति उच्यते। परिभाषा नाम सूत्राणां परिभाषा सूत्रम् इत्यपि अस्ति, तस्य विषयम् अन्यत्। इदानीं नियमरूपेण परिभाषा ये सन्ति प्रत्ययग्रहणे तदन्तग्रहणम् इति परिभाषा अस्ति। एताः परिभाषाः कुत्र पाठिताः इत्युक्ते परिभाषेन्दुशेखर इति ग्रन्थे नागेशभट्ट इत्याख्य वैयाकरणेन सङ्गृहीताः। तर्हि भाष्यकारस्य वा पाणिनेः वा अनुग्रहः अस्ति वा इत्युक्ते भाष्यकारस्य अनुग्रहः अस्ति। यतोहि एताः परिभाषाः महाभाष्ये इतस्ततः यत्र यत्र नियमः आवश्यकः तत्र पाठितः, तत्र तेषाम् उद्भवः प्रदर्शितः महाभाष्ये। इदानीं काश्चन परिभाषाः तत्र न पाठिताः इत्युक्ते वाचनिकरूपेण, vocally they have not been told in Mahabhashya. Then it has been understood by the Vyakhyaanakartas. Vyakhyaanakartrubihi tatra Panini krita sutra सूत्र क्रमेण वा सूत्र परिपाठ्या वा
Paripati itukte the method in which the Panini has composed the sutra. They have derived certain paribhashas. There are derived paribhashas. There are vocally said paribhashas. There are paribhashas which Panini wants you to remember certain things. That is why he has used some usages in his sutras. So idanim tasya spashta avagamanam agre bhavati. इदानीं एषा परिभाषा इति ज्ञास्यामः. प्रत्ययग्रहण परिभाषा इति उच्यते. प्रत्ययग्रहण परिभाषया अस्माभिः डतरडतमा इति कथनेन कतरकतम यतरयतम ततरततम एकतर एकतम इति अष्टौ शब्दाः अस्माभिः गृह्यन्ते. अस्तु. इदानीम् एतावत् पर्यन्तम् एकः अंशः. इदानीम् अग्रिम अंशः एवमस्ति. इदानीम् एकः नियमः एकः प्रश्नः क्रियते. सुप्तिङन्तं पदम् इति पाणिनिः कृतवान्, सूत्रं कृतवान्. सुबन्तं तिङन्तं पदसंज्ञं स्यात् इति तस्य अर्थः. अत्र किमर्थं सुप्तिङ पदम् इति न उक्तवान्? यदि प्रत्ययग्रहण परिभाषा अस्ति चेत् सुप्तिङ पदम् इति तेन वक्तव्यमासीत्. सः किम् उक्तवान्? सुप्तिङन्तं पदम् इति उक्तवान्. अन्तम् इति शब्दस्य योजनं कृतवान् कः? पाणिनिः. तेनैव ज्ञायते संज्ञाविधौ यदा संज्ञा उच्यते प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति ज्ञाप्यते. संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति एकः नियमः. सापि एका परिभाषा अस्ति. संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति नियमः अपि अस्ति. इदानीं सुप्तिङन्तं पदम् इति सूत्रे अन्तग्रहणं अस्मान् ज्ञाप्यते यत् सुप्तिङ पदम् इति कथनेनैव इष्टसिद्धिः स्यात्. इफ सुप्तिङ इति प्रत्ययो प्रत्यय न केवला प्रकृतिः प्रयोक्तव्याः न केवलाः प्रत्ययाः न केवलः प्रत्ययः प्रयोक्तव्यः तर्हि सुबन्तं तिङन्तं पदसंज्ञं स्यात् इति ज्ञायते. किमर्थम् अन्तशब्दस्य प्रवेशः सुप्तिङन्तं पदम् इत्यत्र? तदा उच्यते the very fact that Panini has included anta shabda in suptigantam padam tells us that Panini wants us to understand that when sanya vidhi is being done, pratyagrahana paribhasha will not occur. Pratyagrahana paribhasha will not occur. Sanya vidhau pratyagrahane tadantagrahanam nasti iti jnapanarthameva Paninihi kim kritavan suptingantam padam ityatra anta shabdasya yogam kritavan. These paribhashas are called derived paribhasha. Panini swayam na uktavan sanya vidau pratyagrahane tadantagrahanam nasti iti Paninihi swayam na uktavan. Suptingantam padam ityasya anta shabdasya yogena अस्माभिः एवं स्वीक्रियते. पाणिनेः इष्टम् एवम् अस्ति, पाणिनेः अभिप्रायः एवम् अस्ति इति अस्माभिः तत्र we derive it, अस्माभिः तत्र आकृष्यते, पाणिनिना ज्ञाप्यते, अन्तग्रहणेन पाणिनिना ज्ञाप्यते. इदानीम् एकम् अन्यम् उदाहरणं पश्यामः. तक्तवतु निष्ठा इति सूत्रमस्ति. तक्तवतु निष्ठा. तक्तवतु निष्ठा इति सूत्रस्य वयं पश्यामश्चेत् त प्रत्ययस्य कवतु प्रत्ययस्य निष्ठा संज्ञा अस्ति. इदानीं त प्रत्ययस्य किं? त गतः, गतवान् इति पठितः, लिखितः. त प्रत्ययः. तवतु प्रत्ययः गतवान्, गतवती इत्यादयः. तर्हि प्रत्ययस्यैव निष्ठा संज्ञा, न तु प्रत्ययान्तस्य. किमर्थम् इत्युक्ते तक्तवतु निष्ठा इति संज्ञासूत्रं. संज्ञासूत्रे प्रत्ययग्रहणं यदि क्रियते चेत् तदन्तग्रहणं न कर्तव्यम् इति अन्यः नियमः अस्ति. तेनैव अत्र सुप्तिङन्तं पदम् इत्यपि संज्ञासूत्रमेव. संज्ञासूत्रमेव. तत्रापि
तत्र प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति नियमः तेनैव स्वीकृतः। तस्य उदाहरणं तक्तवतु निष्ठा। द वेरी संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति नियमः कस्मात् उद्धृतः इत्युक्ते सुप्तिङन्तं पदम् इत्यत्र अन्तग्रहणं पाणिनिना कृतं, तेन पाणिनिना ज्ञाप्यते संज्ञाविधौ प्रत्ययग्रहणे अन्तग्रहणं नास्ति, अतः मया अत्र सुप्तिङन्तं पदम् इत्यत्र अन्तग्रहणं कृतम् इति पाणिनिः अस्मान् सर्वान् ज्ञापयति। अस्य उदाहरणं शुद्ध उदाहरणं किं तक्तवतो निष्ठा इति संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इत्यस्य शुद्ध उदाहरणं तक्तवतो निष्ठा इति सूत्रम्। अत्र तप्रत्ययस्य तवतु प्रत्ययस्यैव निष्ठा संज्ञा, न तु गतवान् गतवती कृतवान् कृतवती इत्यस्य कृतः कृता इत्यस्य निष्ठा संज्ञा नास्ति। इदानीम् एतावत् पर्यन्तम् एकः अंशः। इदानीं प्रश्नः क्रियते, अत्र डतरडतमौ प्रत्ययौ इति संज्ञाविधिः सर्वनामसंज्ञाविधिः अस्ति, तथापि अत्र प्रत्ययग्रहणे तदन्ताः ग्राह्याः इति प्रत्ययग्रहणपरिभाषा अस्माभिः अङ्गीकृता। किमर्थम् इति प्रश्नः। तदा उच्यते तथापि इह तदन्तग्रहणं केवलयोः संज्ञयोः प्रयोजनाभावात्। इत्युक्ते इदानीं केवलसंज्ञा, इदानीं सर्वनामसंज्ञायाः केवलसंज्ञायाः प्रयोजनाभावात्, इदानीं डतरडतमौ इति प्रत्ययस्य संज्ञाविधानेन अस्माकं केवलसंज्ञाविधानेन तत्र प्रयोजनं नास्ति। क्वचित् परिभाषा नित्या भवति अनित्या भवति, तदपि अस्माभिः ज्ञातव्यम्। क्वचित् परिभाषाः नित्या वा अनित्या वा इति ज्ञातव्यम्। संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति परिभाषा अनित्या। अनित्या इत्युक्ते सर्वत्र न भवति इत्यर्थः। तदपि स्वीकर्तुं शक्यते। केवलयोः संज्ञायाः, इदानीं संज्ञा अस्ति, सर्वनामसंज्ञा अस्ति, केवल सर्वनामसंज्ञाकरणेन प्रयोजनं किमपि अस्ति वा? किमपि नास्ति। तस्य डतरडतम इति इति यद् शब्दस्य, किं शब्दस्य, एकशब्दस्य योगेन एव तेषां प्रयोगः अस्ति। अतः यद्यपि अत्र प्रयोगशरणाः वैयाकरणाः इति तथैव उच्यते, तदर्थमेव उच्यते प्रयोगशरणाः। वि आल्वेस् वैयाकरणाः प्रयोगम् अनुसृत्यैव गच्छन्ति। प्रयोगः यदि अस्ति चेत् प्रयोगशरणाः ते सूत्रमपि त्यक्तुं ते उद्युक्ताः भवन्ति, प्रयोगाः भवेत्। एवं अत्र इदानीं पुनः समरैस् करोमि। प्रत्ययग्रहणे तदन्तग्रहणम् इति परिभाषा अस्ति। तेन किं कृतं, तेन अस्माभिः डतरडतमौ यद्यपि प्रत्ययौ स्तः, अस्माभिः डतरडतम प्रत्ययान्तशब्दाः स्वीक्रियते। के ते शब्दाः इत्युक्ते किं यद् तद् एक एते शब्दाः यदि डतरडतमौ प्रत्ययाभ्यां यदि युज्यते तर्हि किं भवति? अष्टौ शब्दाः सिद्ध्यन्ति। प्रत्ययग्रहणपरिभाषया अस्माभिः स्वीक्रियते। इदानीं प्रत्ययग्रहणपरिभाषाविषये एकः अंशः अस्ति। संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति अस्माभिः ज्ञायते। सुप्तिङन्तं पदम् इति सूत्रे पाणिनिना अन्तग्रहणं कृतम्, अतः तेन ज्ञाप्यते संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति। तथापि अत्र तदन्तग्रहणम् अत्र स्वीक्रियते। किमर्थं नाम अत्र केवल सर्वनामसंज्ञायाः प्रयोजन डतरडतमप्रत्ययानां सर्वनामसंज्ञायाः प्रयोजनस्य अभावः। प्रयोजनं नास्ति। डतर, इफ् यू गिव् सर्वनामसंज्ञा टु डतर and डतम ओन्ली द प्रत्ययास्, प्रयोजनं नास्ति। प्रयोजनम् अनुद्दिश्य बन्धोऽपि न प्रवर्तते इति पाणिनेः एव उक्तिः। अतः
प्रयोगशरणाः वैयाकरणाः प्रयोगमनुसृत्य अस्माभिः अत्र तदन्तग्रहणं स्वीकृतम्। इदानीम् अवगतं वा सर्व? हरि ओम्। अवगतं वा? इदानीं सर्वादीनि सर्वनामानि इत्यत्र सर्व विश्व उभ उभय डतर डतम। इदानीं कतरः कतमः, यतरः यतमः, ततरः ततमः, अनन्तरम् एकतरः एकतमः। एतेषां रूपाणि कतरः कतरौ कतरे, यतरः यतरौ यतरे, एवं ततरः ततरौ ततरे, एकतरः एकतरौ एकतरे इत्यादि सर्वशब्दवत् भवति। एवं प्रक्रिया अपि एवं स एव। इदानीम् अन्यशब्दः अस्ति। अन्यशब्दः सर्वविश्व उभ उभय डतर डतम अन्यशब्दः सर्वशब्दवत्। अनन्तरम् अन्यतर इति अन्यतर इतर। इदानीम् अन्यतर शब्दस्य विषये अस्माभिः ज्ञातव्यम्। अन्यतर इति अत्रापि डतर प्रत्ययः अस्ति वा इति सन्देहः भवति। तदा उच्यते पुनः अत्र अन्यतरस्य ग्रहणात् अस्माभिः ज्ञायते अन्यतर अन्यतमशब्दौ अव्युत्पन्नशब्दौ। अव्युत्पन्नौ नाम तत्र अर्थवत् अधातुरप्रत्ययः प्रातिपदिकम् इति सूत्रस्य व्याख्यानसमये मया उक्तं व्युत्पन्नाः शब्दाः अव्युत्पन्नशब्दाः इति शब्दाः द्विविधाः। व्युत्पन्नाः शब्दाः नाम प्रकृतिप्रत्ययविभागोपेताः। इदानीं पठति इति अस्ति, पट् इति प्रकृतिः अस्ति, तिङ् इति प्रत्ययः अस्ति, रामः इति अस्ति, रामप्रकृतिः, सु इति प्रत्ययः अस्ति, प्रकृतिप्रत्ययविभागोपेतः। राम इति प्रातिपदिकस्यापि रम् धातोः घञ् प्रत्यये कृते राम इति प्रातिपदिकस्य निष्पत्तिः। एवं व्युत्पन्नाः शब्दाः एते सर्वं धातुजम्। इदानीम् मया उक्तं तत्र डित्त डपित्तादयः केचन अव्युत्पन्नशब्दाः सन्ति। अन्यतर अन्यतमशब्दौ अपि अव्युत्पन्नशब्दौ इत्युक्ते तेषां प्रकृतिप्रत्ययविभागौ न स्तः। अन्यतर अन्यतमशब्दौ। इदानीं सर्वादीनि सर्वनामानि इति गणे अन्यतरशब्दस्य प्रवेशः अस्ति। अन्यतर इत्युक्ते अर्थः कः? अन्यतरः इत्युक्ते अर्थः कः? अन्यतरः इत्युक्ते द्वयोः एकः इति भवति किल। द्वयोः मध्ये एकः इति अर्थः एव अन्यतर शब्दस्य अर्थः। अन्यतमशब्दस्य अर्थः श्रेष्ठः। श्रेष्ठः, किन्तु बहूनां मध्ये एकः। बहूनां मध्ये अन्यतमशब्दस्य बहूनां मध्ये एकः, अन्यतरशब्दस्य द्वयोः मध्ये एकः, द्वयोर्मध्ये एकः इति अस्ति। तत्र अतएव द्विबहुविषये निर्धारणे वर्तते। अन्यतर अन्यतमशब्दौ द्विबहुविषये निर्धारणे वर्तते। निर्धारण इति जानन्ति वा भवान्? निर्धारणा षष्ठी इति भवति किल। निर्धारणं नाम कोऽपि जानाति वा? निर्धारणं नाम किम्? निर्धारणं महादेवन महोदय, निर्धारणं in English differentiating. डिफरेन्शियेटिंग, एक्साक्ट्ली राइट। एग्जाम्पल तत्र उदाहरणं वक्तुं शक्यते वा? अस्तु,
different, actually you are correct. निर्धारणं नाम डिफरेंशिएटिंग और डिफरेंशिएटर स एव अर्थः. इदानीं प्राणिनां मानवः श्रेष्ठः इति वाक्यमस्ति. तत्र निर्धारणम् अस्ति. यदा निर्धारणं भवति तदा षष्ठी विभक्तिः भवति इति विभक्ति नियमः कारकप्रकरणे अस्ति. यतश्च निर्धारणम् इति सूत्रं विद्यते. निर्धारणं नाम इदानीं प्राणिनां मानवः श्रेष्ठः. प्राणी इति एकः जातिः. तत्र अस्माभिः किं क्रियते, मानवस्य विश्लेषः क्रियते, सेपरेशन. वी टेक आउट द मानव फ्रॉम द ग्रुप. प्राणिनां मानवः श्रेष्ठः. एवं गोषु कृष्णा बहुक्षीरा. कृष्णा इति एका गौः अस्ति. कृष्णवर्णीया अपि अस्ति. गोषु कृष्णा बहुक्षीरा, बहुक्षीरं ददाति. एतादृश वाक्येषु निर्धारणम् अस्ति. निर्धारणं नाम सेपरेटिंग. तत्र एकस्मात् एक जातिः वर्तते. जातेः एकस्य अवयवस्य पृथक्करणम्. जाति विल हैव लॉट ऑफ कंपोनेंट्स. अवयवाः बहु सन्ति. मनुष्य जातिषु मानव जातिषु मानवाः बहवः सन्ति. तत्र प्राणिजातिषु प्राणिजाति मध्ये तत्र 86 जातयः सन्ति. एबव वाटर् एवमेव 86 बिलो वाटर्. 86 lakhs species of living beings are there. तत्र मानवः एकः. one species. Man is one species. प्राणिनां मानवः श्रेष्ठः. 86 प्राणिषु अस्माभिः किं क्रियते, मानवं पृथक् कृत्वा वाक्ये उच्यते. स एव निर्धारणम् इति उच्यते. यदा निर्धारणं भवति वाक्ये तदा समुदायस्य षष्ठी विभक्तिः इति उच्यते. एवं किं भवति, निर्धारणम् अस्ति. अत्रापि अन्यतमशब्दौ अव्युत्पन्नौ द्विबहुविषये निर्धारणे वर्तते. अन्यतर इत्युक्ते द्वयोः मध्ये एकः, अन्यतमा इत्युक्ते बहूनां मध्ये एकः. इदानीम् अन्यतमशब्दस्य पाठः गणे न अस्ति. इदानीं गणे वयं पश्यामश्चेत् गणे अन्यतमशब्दस्य पाठः नास्ति. अतः किं भवति, अन्यतमः, अन्यतमौ, अन्यतमाः इति रामशब्दवत् भवति अन्यतमशब्दः. अन्यतरशब्दस्तु सर्वशब्दवत् भवति. अन्यतरः, अन्यतरौ, अन्यतरे इति सर्वशब्दवत् भवति. सर्वनामसंज्ञा प्राप्नोति. तेन किं भवति, जशस्वी इति भवति. स्मै, स्मात्, स्मिनौ सर्वं भवन्ति. एवं अन्यतर, अन्यतर, इतर इति शब्दः अन्य इति अर्थे वर्तते. इतर इति शब्दः अन्य इति अर्थे एव वर्तते. सर्वशब्दवत् भवति. इतरः, इतरौ, इतरे. त्वत्, त्व इति शब्दौ अन्यपर्यायौ एव स्तः. तत्र केचन वदन्ति त्वत् इत्यस्य एकः उदात्तः, अपरः अनुदात्तः. अहमपि दृष्टवान्. तत्र व्याख्याने एवमेव अस्ति. एकः तान्तः, अन्यत्तु अकारान्तः इति केचन वदन्ति. यत्किमपि भवतु, त्व इति स्वीक्रियते चेत् एतद् अजन्तपुल्लिङ्गप्रकरणम्. अतः अकारान्तः एव स्वीक्रियते.
त्व इति स्वीक्रियते चेत् किं भवति अन्यपर्यायौ तत्र अन्यपर्यायौ नाम सर्वशब्दवत् नेम इति शब्दः अस्ति अर्ध इति नेम शब्दस्य अर्थः नेम इति शब्दस्य अर्ध इति अर्थः एवं नेमः नेमः नेमौ नेमे नेम सम सम सर्वपर्यायः तुल्यपर्यायस्तु न इदानीं समशब्दस्य अर्थद्वयमस्ति सर्व सम सर्व इति अर्थः समशब्दस्य तुल्य इति अस्ति यथा संख्यमनुदेश समानाम् इत्यत्र तुल्य इति अस्ति समानाम् इति तत्रैव आगतम् तुल्यशब्दस्य सर्वनामसंज्ञा नास्ति तुल्यार्थ समशब्दस्य सर्वनामसंज्ञा नास्ति यथा संख्यमनुदेश समानाम् इति पाणिनेः एव प्रयोगः समः सर्वपर्यायः यद्यपि यदा सर्वपर्यायः अस्ति तदा एव सर्वनामसंज्ञा तदा समः समौ समे इति भवति इदानीं सीमा इति अस्ति सीमा इत्यपि सर्वशब्दस्य पर्यायः एवं तदनन्तरं गणसूत्राणि सन्ति पूर्वापर अवर दक्षिणोत्तरापराधराणि व्यवस्थायाम् असंज्ञायाम् गणसूत्राणि सन्ति सीमशब्दस्य अर्थः सर्वपर्यायः सीमशब्दस्यापि आल् सर्व इत्येव अर्थः इदानीं पूर्वपरावर दक्षिणोत्तरापराधराणि व्यवस्थायाम् असंज्ञायाम् इति गणसूत्रम् अस्ति गणसूत्रं कुत्र अस्ति सर्वादिगणे पठितः गणसूत्रम् अस्ति सर्वादिगणे पठितः स्वमज्ञातिधनाख्यायाम् इत्यपि पठितः अन्तरं बहिर्योगोपसंव्यानयोः इत्यपि पठितः अत्र सर्वनामशब्दाः सन्ति तत्तु अग्रे अपि पाणिनिसूत्रेणापि उच्यते तत् किमर्थमिति अग्रे पश्यामः त्यदादि तदनन्तरं त्यद् तद् यद् एतद् इति त्यदादि 12 शब्दाः सन्ति एक इति शब्दः अदन्तः अस्ति अस्य अर्थः संख्याभिन्न यदि संख्याशब्दः एकशब्दः अस्ति चेत् नित्यम् एकवचनान्तः एकः एका एकम् इति भवति तत्तु वयं जानीमः यदि संख्याभिन्नार्थशब्दः अस्ति चेत् तदा एव तस्य सर्वनामसंज्ञा संख्याभिन्नार्थशब्दः अन्य प्रधान प्रथम केवल साधारण समान अल्प एते अर्थाः एकशब्दस्य भवन्ति तद् श्लोकम् अपि अस्ति अग्रे अपि वक्ष्यामि अहं तर्हि एकशब्दस्य संख्याभिन्नार्थः अपि अस्ति इदानीम् एकं सुभाषितं विद्यते तस्य पाठभेदः अस्ति अतः तत् उदाहरणरूपेण वक्तुं शक्यते वा इति तत्र नीतिशतके प्रायः नीतिशतके वा वैराग्यशतके वा अस्ति ये के सत्पुरुषाः परार्थघटकाः स्वार्थान् परित्यज्य ये सामान्यास्तु परार्थमुद्यमभृतः स्वार्थाविरोधेन ये तेमी मानुषराक्षसाः परहितं स्वार्थाय निघ्नन्ति ये तु घ्नन्ति निरर्थकं परहितं ते केन जानीमहे इति सुभाषितमस्ति अत्र पाठभेदः अस्ति प्रथम सुभाषितस्य आरम्भः ये ते सत्पुरुषाः इति एकः पाठः ये के सत्पुरुषाः इति एकः पाठः ये के सत्पुरुषाः इति पाठः यदि स्वीक्रियते in some of the manuscripts of नीति शतका ये के सत्पुरुषाः इति उक्तम् तत्र एके सत्पुरुषाः इत्यत्र एकः एकौ एके इति सर्वनामशब्दत्वेन स्वीकृतः एकशब्दः तस्य अर्थः विरलाः इति स्वार्थान् परित्यज्य परार्थघटकाः सत्पुरुषाः एके इत्युक्ते विरलाः न्यूनाः अल्पाः अल्पसंख्याकाः इति अर्थः एके इत्युक्ते अल्पसंख्याकाः न तु एकसंख्या तत्र उदाहरणम् एके इति उदाहरणं नीतिशतके अस्ति
एवं एकशब्दः अन्य प्रधान प्रथम केवल साधारण समान अल्प एतेषु अर्थेषु समभवन्ति तदा सर्वनामसंज्ञा भवति तदा एकः एकौ एके इति रूपं भवति। इदानीं अस्माभिः सर्वादिगणे पठितानां शब्दानाम् एकवारं ज्ञानं प्राप्तम्। इदानीं पूर्वपरावर दक्षिणोत्तरापराधराणि तत्र पूर्वादि नव स्वमज्ञाति धनाख्यायाम् एतेषां सर्वेषाम् अग्रे सूत्रं पाणिनिसूत्रमपि आगच्छति। तत्र पश्यामः तेषाम् अर्थं रूपं प्रक्रिया सर्वं तत्र पश्यामः। इदानीम् अत्र पर्यन्तं सन्देहाः सन्ति वा? किमपि प्रश्नः अस्ति वा? शारदा भगिनी किमपि प्रश्नः अस्ति वा? अग्रे गच्छामः वा? अस्तु जि। மீட்டிங் ஐடின்னு போடுமா? பழைய மீட்டிங் ஐடி சொல்லாத. पूर्वपरावर दक्षिणोत्तरापराधराणि व्यवस्थायाम् असंज्ञायाम् इति सूत्रं विद्यते। पाणिनिसूत्रमेतत्, न तु गणसूत्रम्। इदानीम् अत्र पदत्रयं विद्यते। पूर्वपर अवर दक्षिण उत्तरापर अधराणि व्यवस्थायाम् असंज्ञायाम् इति पदत्रयम्। प्रथमाध्यायस्य प्रथमपादे एव एतत् सूत्रं विद्यते। विभाषा जसि इति इत्यस्मात् विभाषा जसि इति अनुवर्तते। अत्र सूत्रार्थः एवं वर्ण्यते। एतेषाम् इत्युक्ते एतेषां नाम पूर्वपर अवर दक्षिण उत्तर अपर अधर एतेषां सप्तानां व्यवस्थायाम् असंज्ञायां सर्वनामसंज्ञा भवति। सर्वनामसंज्ञा गणसूत्रात् या प्राप्ता सा जसि वा स्यात्। इदानीं प्रश्नः एवं कर्तव्यम्। गणसूत्रे अपि एतदेव सूत्रम् अस्ति, पुनः अत्र एतस्यैव सूत्रस्य किमर्थम् आवृत्तिः इति प्रश्नः, प्रथमप्रश्नः। तदा उच्यते पाणिनिना किमर्थं पृथक् सूत्रं कृतम् इत्युक्ते यद्यपि गणसूत्रे अस्ति तथापि अत्र कृतं सूत्रं कृतम्। केवलं किमर्थं? विभाषा जसि इति अनुवृत्त्यर्थं। जसि सु औ जस् इति जस् प्रत्ययः यदा भवति तदा विकल्पेन सर्वनामसंज्ञा। इदानीं गणसूत्रेण किं प्राप्तं? पूर्वपर अवर दक्षिण उत्तर अपर अधर एतेषां सर्वेषां सर्वनामसंज्ञा प्राप्ता। सर्वनामसंज्ञा प्राप्तिः नाम किं भवति? सर्वनामसंज्ञा निमित्तकार्याणि भवन्ति। संज्ञा निमित्तकार्याणि कानि इत्युक्ते तत्र जशसि सर्वनाम्नस्मै ञसिज्ञोः स्मास्मिनौ आमि सर्वनाम्नस् एते एव सर्वनामकार्याणि। इदानीं यदि अत्र पृथक् सूत्रं पाणिनिना न क्रियते स्म तर्हि विभाषा जसि इति अनुवृत्तिः अत्र न स्यात्। यदि विभाषा जसि इति अनुवृत्तिः न स्यात् तर्हि किं स्यात्? सर्वत्र सर्वनामसंज्ञा कार्याणि भवति। जसि अपि सर्वः सर्वौ सर्वे पूर्वः पूर्वौ पूर्वे इत्येव भवति स्म। अस्माकं रूपं तत्र किम् इष्टम् इत्युक्ते विकल्परूपम् इष्टम्। पूर्वे अपि रूपम् आवश्यकं, पूर्वाः इत्यपि रूपम् आवश्यकम्। एवमेव पर इत्यस्यापि परे पराः, अवरे अवराः, दक्षिणे दक्षिणाः, उत्तरे उत्तराः, अपरे अपराः, अधरे अधराः इति विकल्परूपाणि अस्माभिः इष्टम्। अतः पाणिनिना पृथक् सूत्रं
कृतम् अत एव अस्य सूत्रस्य अर्थः एतेषां एतेषां सप्त शब्दानां व्यवस्था नाम किम् इति अग्रे पश्यामः। व्यवस्थायाम् असंज्ञायां संज्ञा न भवेत् व्यवस्था भवेत् संज्ञा न भवेत्। व्यवस्था नाम का इति वयम् अग्रे पश्यामः। व्यवस्थायां यदा व्यवस्था भवति संज्ञा न भवति तदा सर्वनाम संज्ञा गणसूत्रात् या प्राप्ता सर्वत्र इत्युक्ते पंचसु स्थलेषु सर्वत्र या प्राप्ता सा जसि एव विकल्प्यते। जसि वा स्यात्। जसि नाम जस् प्रत्ययस्य स्थाने सुओजस् जसि विकल्प्यते। एवम् अस्माभिः जसि रूपद्वयं प्राप्यते। इदानीम् अग्रे गच्छामः। व्यवस्था नाम किम्? स्वाभिधेयापेक्षावधिनियमो व्यवस्था इति स्वयं मूलकारः स्वयमेव वदति। स्वाभिधेयापेक्षावधिनियमो व्यवस्था। तत्र किम् इति पश्यामः। एकनिमिषम्। इदानीं गणसूत्रे यद्यपि पाठितः एतेषां सप्तशब्दानां जसि विकल्पार्थं तत्र पुनः पाठः। क्षम्यताम्। व्यवस्था नाम किम् इत्युक्ते स्वस्य अभिधेयेन अपेक्षस्य अवधेः नियमः। उदाहरणं पश्यामः तदनन्तरं तस्य स्वाभिधेया इत्यादि वाक्यं प्रति आगच्छामः। इदानीं काशीपूर्वा इति उदाहरणम् अस्ति। काशीपूर्वा इति यदा वाक्यम् उच्यते तदा अस्माभिः कुतः पूर्वा इति प्रश्नः झटिति आकाङ्क्षा उत्पन्ना भवति। तदा अस्माभिः उच्यते प्रयागात् काशी प्रयागात् पूर्वा इति अस्माभिः उच्यते। इदानीं पूर्वा शब्दस्य अत्र पूर्वदिशस्थितकाशीदेशः इत्यर्थः। एवम् अत्र व्यवस्था अस्ति। व्यवस्था नाम स्वस्य अभिधेयेन अपेक्षस्य अवधेः नियमः। This can be easily explained in English. Vyavastha is a relative position. Relativity. Something is said to be east. See, east iti uchyate, north iti uchyate, south iti uchyate, west iti uchyate, पूर्व पर पश्चिम इति उच्यते। कस्मात् इत्युक्ते सुमेरु पर्वतः अस्ति मध्ये, भारतस्य मध्ये सुमेरु पर्वतः तत्र अस्ति। सुमेरु पर्वतस्य उत्तरे अस्ति चेत् उत्तरं, दक्षिणे अस्ति चेत् देयर इज अ रेफरेंस पॉइंट। See, for the earth equator may be a reference point. For India Sumeru Parvata is a reference point. एवं काशी पूर्वा इति उच्यते चेत् पूर्वा इत्युक्ते कुतः पूर्वा? प्रयागात् पूर्वा। अत्र काशी अत्र तत्र पूर्वा शब्दः पूर्वादिशस्थित काशी देशवाची अत्र अस्ति। पूर्वे रावणादयः आसन्। पूर्वे रावणादयः आसन्। पूर्वे नाम केभ्यः पूर्वे इति वयं प्रश्नं पृच्छामश्चेत् कंसादिभ्यः पूर्वे रावणादयः आसन्। कालवाची। पूर्वस्यां दिशि रविः उदेति इति प्रश्नः इति अस्ति। उदाहरणमस्ति। पूर्वस्यां नाम तत्तु प्रसिद्ध उदाहरणं। पूर्वस्यां नाम कस्मात्? सुमेरुपर्वतात् पूर्वस्यां दिशि इति अस्माभिः एवं एतादृश स्वस्य अभिधेयेन नाम वाच्येन अपेक्ष्यस्य नाम अपेक्ष्यमाणस्य अवधेः नियमः, लिमिट्स, रिलेटिव पोजिशनिंग, दिस पर्टिकुलर थिंग इज कॉल्ड व्यवस्था। यत्र व्यवस्था भवेत् पूर्वपरावर दक्षिणोत्तरापराधराणि इत्यत्र सर्वत्र व्यवस्था भवेत् असंज्ञायां भवेत्, तदा एव सर्वनामसंज्ञा भवति। इदानीं दक्षिणाः घातकाः कुशलाः इत्यर्थः। दक्षिणाः घातकाः इति अपरम् उदाहरणम्। व्यवस्थायां किं व्यवस्था किमर्थं भवेत् इत्युक्ते यत्र यत्र व्यवस्था तत्र तत्र सर्वनामसंज्ञा, यत्र व्यवस्था नास्ति तत्र सर्वनामसंज्ञा नास्ति। दक्षिणाः घातकाः नाम कुशलाः इत्यर्थः। कुशलाः घातकाः तत्र अत्र दक्षिणाः कुशलाः इत्यर्थः। दक्षिणशब्दस्य
चतुरः कुशलः इत्यर्थः। अत्र अवधिनियमः नास्ति, अत्र सा आकाङ्क्षा नास्ति, कस्मात् कुशलाः इत्यादि सर्वं नास्ति, अतः आकाङ्क्षा नास्ति, व्यवस्था नास्ति, अतः सर्वनामसंज्ञा नास्ति। तर्हि दक्षिणाः घातकाः इत्येव भवति, दक्षिणे इति न भवति। एवम् उत्तरशब्दस्यापि असंज्ञायां किम् उत्तराः कुरवः, अत्र व्यवस्था अस्ति। उत्तराः नाम सुमेरुपर्वतस्य उत्तरप्रदेशः इति। कुरवः इति उक्तत्वात् उत्तरशब्दस्य उत्तराः कुरवः इत्युक्ते कुरुदेशस्य संज्ञा एव उत्तराः। तत्र प्राचीनव्यवस्था एवमस्ति, उत्तराः नाम कुरवः, कुरुदेशस्य जनाः इति उत्तराः इति स्वीक्रियन्ते। अत्र संज्ञा अस्ति, व्यवस्था अस्ति, परन्तु संज्ञा अस्ति, अतः असंज्ञायाम् इति उक्तत्वात् अस्मिन् सूत्रे अत्र सर्वनामसंज्ञा न भवति। एवं पुनः पश्यामः। पूर्वपरावरदक्षिणोत्तरापराधराणि व्यवस्थायाम् असंज्ञायाम्। इदानीं सूत्रे समासः अस्ति। कथम् अस्ति? किम् अस्ति? पूर्वञ्च परञ्च अवरञ्च दक्षिणञ्च उत्तरञ्च परञ्च अधरञ्च पूर्वपरावरदक्षिणोत्तरापराधराणि इतरेतरद्वन्द्वसमासः। किमर्थम्? अत्र शब्दस्वरूपम् इति अध्याह्रियते, विशेष्यम् अध्याह्रियते। एवं भवति असंज्ञायां न संज्ञायाम् असंज्ञायां संज्ञाभिन्न व्यवस्थार्थे भवति। व्यवस्था नाम का? स्वाभिधेयापेक्षावधिनियमो व्यवस्था इति मूलकारः वदति। सो स्वाभिधेय सेल्फ रेफरेंस, I'll just tell individual words. Swa abhideya, self reference. Abhideya means identification of self. Apeksha vadhiniyama, by with reference to a relative position, with reference to a reference, frame of reference. Avadhiniyama is a frame of reference. Tatra physics mathematics मध्ये frame of reference इति भवति। यदि कोऽपि physics अध्ययनं कृतवान्, frame of reference इति भवति। फ्रेम ऑफ रेफरेंस नाम एकं मूलभूत अस्ति। अस्तुत्तरस्यां दिशि देवतात्मा हिमालयो नाम नगादिराजः पूर्वापरौ तोयनिधीव गाह्य स्थितः पृथिव्या इव मानदण्डः फ्रेम ऑफ रेफरेंस नाम मानदण्डः। मानं कुत्र, अस्मात् प्रदेशात् मानं कर्तव्यं, मेजरिंग, फ्रेम ऑफ रेफरेंस। अवधिनियमः फ्रेम ऑफ रेफरेंस। स्व अभिधेयापेक्षावधिनियमो व्यवस्था। यदि एतादृश अस्ति चेत् व्यवस्था इति उच्यते। इदानीं दक्षिणाः घातकाः यत् व्यवस्था भवेत्, संज्ञा न भवेत्, तदा एव सर्वनामसंज्ञा भवति एतेषां सप्तशब्दानाम्। उदाहरणं तु काशीपूर्वा, पूर्वे रावणादयः, पूर्वस्यां दिशि रविः उदेति इत्यादयः व्यवस्था अस्ति, संज्ञा नास्ति, अतः अत्र सर्वनामसंज्ञा प्राप्ता। गणसूत्रे पाठितः पुनः अत्र पाठस्तु जसि विकल्पार्थम्। व्यवस्थायां किम् इति दलकृत्यं यदि क्रियते चेत् दक्षिणाः घातकाः इति उच्यते। दक्षिणाः नाम कुशलाः इत्यर्थः, कुशलाः घातकाः। एवं अत्र व्यवस्था नास्ति। असंज्ञायां किं व्यवस्था अस्ति, संज्ञापि अस्ति चेत् तथापि न भवति। यथा उत्तराः कुरवः। उत्तराः इत्युक्ते कुरु इति उत्तरशब्दस्य अर्थः। यद्यपि उत्तरशब्दस्य दिग्वाची अर्थः सुमेरुपर्वतात् दिग्वाची अर्थः अस्ति, तथापि कुरु इति अर्थः अपि स्वीक्रियते। अतः संज्ञापि अस्ति, व्यवस्थापि अस्ति, संज्ञापि अस्ति, अतः सर्वनामसंज्ञा न भवति। उत्तराः इत्येव भवति, उत्तरे इति न भवति। इदानीं एतत् सूत्रेण
अस्माकं पूर्वे जसि किं भवति? पूर्वे पूर्वाः, परे पराः, अवरे अवराः, दक्षिणे दक्षिणाः, उत्तरे उत्तराः, अपरे अपराः, अधरे अधराः इति रूपाणि भवन्ति। एतावत्पर्यन्तम् अवगतं वा सर्वैः? अग्रिमसूत्रं स्वमज्ञातिधनाख्यायाम्। स्वमज्ञातिधनाख्यायाम् एतदपि सुलभमस्ति। स्वम् अज्ञातिधनाख्यायाम् स्व इति शब्दः अस्ति, तस्य चत्वारः अर्थाः समभवन्ति। आत्मा, आत्मीय, ज्ञाति, धन इति स्वशब्दस्य अर्थः। अत्र उच्यते स्वमज्ञातिधनाख्यायाम् अज्ञातिधनाख्यायाम् ज्ञातिधनवाची स्वशब्दः न तु सर्वनामसंज्ञां प्राप्नोति। आत्मा, आत्मीय इति अर्थः यदा भवति तदा एव सर्वनामसंज्ञा, स एव सूत्रस्य अर्थः अपि। इदानीम् अग्रे पठामः। ज्ञातिधन अन्यवाचिनः स्वशब्दस्य या प्राप्ता संज्ञा जसि वा स्यात्। अत्रापि एवमेव अस्ति। गणसूत्रे पाठितः सर्वनाम गणे पाठितः, तथापि अत्र किमर्थं पुनः पाठितः पाणिनिना सूत्ररूपेण इत्युक्ते जसि विकल्पार्थम्। एवं स्वे स्वाः, आत्मीयाः आत्मनः इति रूपद्वयं भवति। आत्मीयाः आत्मनः इति अर्थः अस्ति। ज्ञातिधनवाचिनस्तु स्वाहा, ज्ञातयः। ज्ञाति नाम बन्धुः। धन भवन्तः जानन्ति, धन अर्थः। एवम् आत्मा आत्मीय अर्थे भवति चेत् स्वे स्वाहा इति भवति। ज्ञातिधन अर्थे स्वशब्दः अस्ति चेत् स्वाहा इत्येव रामशब्दवत् रूपं भवति। अन्तरं बहिर्योगोपसंव्यानयोः। अन्तरं बहिर्योगोपसंव्यानयोः। अत्र पदद्वयमस्ति, अन्तरं बहिर्योग उपसंव्यानयोः। इदानीं बहिः नाम अनावृतप्रदेशः, बहिर्योग अनावृतप्रदेशः, तेन सम्बन्धः। बहिः विद्यमानार्थ इत्युक्ते उपसंव्यानं नाम परिधानं नाम वस्त्रेण आच्छादनम्, अन्तरीयं वस्त्रम्, एवम् आच्छादनम्। एवं बाह्ये परिधानीये च अर्थे, बाह्ये नाम बाह्यार्थे, परिधानीये च अर्थे अन्तरशब्दः अस्ति। अन्तरशब्दस्य गणसूत्रे सर्वनामसंज्ञा नित्यं प्राप्ता, जसि विकल्प्यते। इदानीम् अन्तरं बहिर्योगोपसंव्यानयोः इति सूत्रेण जसि विकल्प्यते, तेन अन्तरे अन्तराः इति रूपः। अन्तरे अन्तराः गृहाः इत्युक्ते बाह्याः इत्यर्थः। बाह्याः गृहाः, बाह्याः गृहाः। इदानीं तत्र चाण्डालाः आसन्, पूर्वं चाण्डालाः आसन्। तेषां गृहाणि नगरस्य बहिप्रदेशे आसन्। तदा एषः प्रयोगः। अन्तराः गृहाः इत्युक्ते तत्र बाह्याः चाण्डालानां गृहाः इति वक्तुं शक्यते। तत्र मनुस्मृतौ दशमाध्याये अन्तराः गृहाः इति प्रयोगः अस्ति। मनुस्मृतौ अस्ति। मनुस्मृतौ तत्र दशमाध्यायस्तु तत्र चातुर्वर्ण्यव्यवस्था इत्यादि विषये अस्ति। तत्र चाण्डालानां गृहाः नगरस्य बाह्यप्रदेशे अस्ति इति
अहं सम्यक् न स्मरामि, परन्तु मनुस्मृतौ अस्ति इति जानामि। दृष्ट्वा पुनः वदामि। अन्तरे अन्तराः ग्रहाः, एवम् अन्तरशब्दः बाह्यार्थे अस्ति अत्र। इदानीम् अन्तराः शाटकाः, अन्तराः शाटकाः, अन्तराः नाम अन्तराः शाटकाः, परिधानीयाः वस्त्राः। परिधानीयाः इत्युक्ते अन्तराः शाटकाः नाम अधोभागे, शरीरस्य अधोभागे या शाटकाः, शाटकाः नाम वेष्टि इत्यपि वक्तुं शक्यते। तत्र वेष्टि इत्यादि, पुरुषाणां कृते वेष्टि इत्यादि शाटिका अपि भवति। अन्तराः शाटकाः। एवम् अन्तरशब्दः अत्र परिधानीये, परिधीयते, उपसंवीयते इति उपसंव्यानम् इत्यादि अर्थे अस्ति। अतः विकल्पेन जसि सर्वनामसंज्ञा किं भवति? अन्तरे अन्तराः भवति। इदानीं बहिर्योगोपसंव्यानयोः इति यदि न उच्यते, अनयोः ग्रामयोः अन्तरे तापसः प्रविशति, अनयोः ग्रामयोः अन्तरे तापसः प्रविशति, अन्तरशब्दः अत्र मध्यदेशः इति अर्थे अस्ति। अत्र अन्तरशब्दः न तु सर्वनामशब्दः, यतः अन्तरशब्दः बहिर्योगोपसंव्यानयोः, बाह्यार्थे नास्ति, उपसंव्यानार्थे नास्ति, मध्यदेशः इति अर्थे अस्ति। अतः अत्र न सर्वनामसंज्ञा। आवयोः अन्तरे जाताः पर्वताः सरितो द्रुमाः इति अपि एकम् उदाहरणमस्ति। आवयोः अन्तरे जाताः पर्वताः सरितो द्रुमाः, एतत् उदाहरणं समीचीनमस्ति। अनयोः ग्रामयोः अन्तरे तापसः प्रतिवसति इत्यादि अत्र बाह्यार्थे नास्ति, बाह्यार्थे नास्ति, उपसंव्यानार्थे नास्ति अन्तरशब्दः। अतः तस्य सर्वनामसंज्ञा नास्ति। पूर्वादिभ्यो नवो वा इति अग्रिमसूत्रम्। अत्र पूर्वादिभ्यो नवो वा इत्युक्ते अस्माभिः नव इत्युक्ते नवसङ्ख्याकाः। पूर्व कुत्र अस्ति? पूर्व नवशब्दाः के? पूर्व, पर, अवर, दक्षिण, अपर, अधर, सप्तशब्दाः। अनन्तरं नव अस्ति। नव इत्युक्ते अग्रिमद्वौ। पूर्व परावरद स्व अंतर, स्वम् अंतर, स्वमज्ञाति धनाख्याय स्वम् अन्तरम्, स्वम् अन्तरं। तर्हि नवशब्दाः अभवन्। येभ्यः नवभ्यः शब्देभ्यः न्यसिज्ञोः स्मात्स्मिनौ वाब्स्तः इति, पूर्वादिभ्यः नवभ्यः न्यसिज्ञोः स्मात्स्मिनौ इति अनुवृत्तिः अस्ति। सप्तमाध्यायस्य सूत्रमेतत्, सप्तमाध्यायस्य सूत्रमेतत्। पूर्वादिभ्यो नवभ्यो वा इति सप्तमाध्यायस्य सूत्रम् अङ्गाधिकारे अस्ति। येभ्यः नवभ्यः न्यसिज्ञोः स्मात्स्मिनौ वास्तः, एवं पूर्वस्मात्, पूर्वात्, पूर्वस्मिन्, पूर्वे इति स्मात्स्मिन् यत्र भवति तत्र विकल्प
रूपं भवति। एवं पूर्वशब्दस्य पूर्वे पूर्वाः इति जसि विकल्पः, ङसि विकल्पः, पूर्वस्मात् पूर्वात् इति ङसि विकल्पः, स्मिन् सप्तमी विभक्तौ, पूर्वस्मिन् पूर्वे इति सप्तमी विभक्तौ अपि विकल्पः। अवगतं? पूर्वादि नवशब्दानामपि एवमेव परशब्दस्यापि परस्मात् परात्, परस्मिन् परे, अवरस्मात् अवरात्, अवरस्मिन् अवरे, दक्षिणस्मात् दक्षिणात्, दक्षिणस्मिन् दक्षिणे, उत्तर अस्ति किल, उत्तरस्मात् उत्तरात्, उत्तरस्मिन् उत्तरे, अपरस्मात् अपरात्, अपरस्मिन् अपरे, अधरस्मात् अधरात्, अधरस्मिन् अधरे, स्वस्मात् स्वात्, स्वस्मिन् स्वे, अन्तरस्मात् अन्तरात्, अन्तरस्मिन् अन्तरे, एवं भवति। षष्ठी बहुवचने? षष्ठी बहुवचने अवरेषां, पूर्वेषाम् इत्येव भवति। षष्ठी बहुवचन पूर्वेषाम्। अत्र ङसिञ्ज्ञोः एव अस्ति किल अस्मात्मिनौ। सूत्रं षष्ठी बहुवचने किम् अस्ति? आमि सर्वनाम्नः सुट्। यदि सर्वनामशब्दः न स्यात् तर्हि पूर्वशब्दस्य षष्ठी विभक्तिः बहुवचनं पूर्वाणाम् इति। यदि सर्वनामः न स्यात्, यदि सर्वनामः न स्यात् तदा पूर्वाणाम् इति भवति। एतत् किमर्थं पृथक् दत्तं? पूर्वादिभ्यः नवभ्यो वा इति सूत्रस्य प्रयोजनं किम्? यदि सर्वनामशब्दः न स्यात् तर्हि रामशब्दवत् इति पूर्वमेव उक्तं किल, पूर्वशब्दस्य उदाहरणार्थं। पूर्वादिभ्यो नवभ्यो वा इति इदानीं पूर्वादि गणसूत्रमस्ति। गणसूत्रे किं कृतं? गणसूत्रे किं सर्वादिगणे पठितत्वात् सर्वशब्दवत् सर्वं भवति। इदानीं जसि विकल्पः इति जसि विकल्पः कृतः पूर्वापर इदानीम् आगतं किल सूत्रम्। पूर्वपरावर दक्षिणोत्तरापराधराणि व्यवस्थायाम् असंज्ञायाम् इति सूत्रेण जसि विकल्पः कृतः। इदानीम् एतत् सूत्रं न स्यात् तर्हि किं स्यात्? जसि विकल्पः केवलं सर्वनामसंज्ञा एव। केवलं सर्वनामसंज्ञा एव स्यात्। अतः अस्माभिः पूर्वात् इति रूपसिद्ध्यर्थं पुनः एतत् सूत्रस्य आवश्यकता अस्ति। अस्ति वा नास्ति वा? अस्ति। अतः उक्तम्। षष्ठी बहुवचने नास्ति वा तर्हि? षष्ठी बहुवचने किम् अस्ति? सर्वशब्दवत् अस्ति, विकल्पः नास्ति। पूर्वशब्दस्य यदि सर्वनामसंज्ञा न स्यात् तर्हि षष्ठी बहुवचनमपि सर्वशब्दवत् एव वा? पूर्वाणाम् इति रूपं न भवति वा? पूर्वशब्दस्य पुनः उच्यताम्। पूर्वशब्दस्य यदि सर्वनामसंज्ञा न स्यात्, रामशब्दवत् उपयुज्यते तर्हि पूर्वाणाम् इति भवति वा, नो चेत् पूर्वेषाम् इत्येव भवति वा? इदानीं सिचुएशन् द्वयमस्ति भगिनि। अत्र यदि सर्वनामशब्दः अस्ति वा नास्ति वा। इदानीं सर्वनामशब्दानां विषये एव चर्चा। सर्वादिगणे प्रविष्टाः वयं सर्वनामशब्दानां विषये एव चर्चा। अस्तु। पूर्वशब्दः यदि सर्वनामः नास्ति अत्र चर्चा एव नास्ति तस्य। Now what we are see, suppose there is a person called Sarva. सर्वो नाम कश्चित्, his name, तस्य नाम सर्व इति अस्ति। तस्य किं रूपं भवति? रामशब्दवत् भवति। पूर्व, there is a पूर्वो नाम कस्यचित् पुरुषस्य
पुरुषस्य नाम अस्ति पूर्व भवति किल पूर्व सर्व इत्यादि शार्ट् फॉर्म्स् भवन्ति तत्र पूर्वो नाम कश्चित् तस्य सर्वनामसंज्ञा नास्ति अत्र किमपि कथनस्य आवश्यकता एव नास्ति इदानीं पूर्वशब्दः सर्वनामः अस्ति सर्वनामशब्दस्य रूपं कथं भवति सर्वशब्दवत् भवति वा इति प्रश्नः सर्वशब्दवत् न भवति जसि विकल्पः अस्ति इति अपवादः प्रदर्शितः अन्यत्र कुत्रापि अन्यत्र किमपि व्यत्यासः अस्ति वा तदा पूर्वादिभ्यो नवभ्यो वा इति सूत्रम् उक्तम् पूर्वादिभ्यो नवभ्यो वा इति ञसिज्ञोः स्मार्स्मिनौ इति तत्र ञस् ञो मध्ये सप्तमी पंचमी मध्ये विकल्पः प्रदर्शितः षष्ठी विषये किमपि न उक्तम् किमपि न उक्तम् इति कारणतः सर्वशब्दवत् भवति यतोहि सर्वनाम गणे पाठितः अस्तु इति भवति अस्तु अस्तु महोदय संबोधनविषये किमपि न उक्तं तत्रापि हे पूर्वे हे पूर्वः अस्ति वा अस्ति अस्ति सर्वत्र संबोधनम् अस्ति केवलं तद् यद् इत्यादि शब्देषु तत्र त्यदादीनां विषये एव संबोधनम् अवरुध्यते अत्र तु सर्वत्र संबोधनम् अस्ति एव सर्वत्र अस्ति सर्वशब्दस्य संबोधनम् अस्ति पूर्वशब्दस्य अस्ति इदानीं जसि इति उक्तत्वात् सम्बोधनमपि तत्रैव अन्तर्भवति किल जस् प्रत्यये एव हे पूर्व जसि इति उक्तत्वात् हे पूर्वे रूपद्वयमस्ति वा हे पूर्वे हे पूर्व हे पूर्वौ हे पूर्वे हे पूर्वाः जसि इति उक्तत्वात् संबोधनं प्रथमा अतः जसि इति उक्तत्वात् तत्रापि अन्तर्भवति एवं सर्वत्र हे अवरे हे अवराः हे उत्तरे हे उत्तराः हे परे हे पराः हे दक्षिणे हे दक्षिणे इति सर्वत्र भवति पूर्वादिभ्यो वा इति उक्तं पूर्वशब्दस्य एवं पंचमी सप्तमी विभक्तौ विकल्पः सर्वनामसंज्ञा विकल्पः सर्वनामसंज्ञा विकल्पः नाम विकल्पः नाम किम् एक प्रवृत्तिः अप्रवृत्तिः प्रवृत्तिः अप्रवृत्तिः प्रवृत्तिः अप्रवृत्तिः एतदेव विकल्पः नाम पूर्व सर्वनामसंज्ञा प्रवृत्तिः पूर्वस्मात् सर्वनामसंज्ञा अप्रवृत्तिः पूर्वात् सर्वप्रवृत्तिः पूर्वस्मात् अप्रवृत्तिः पूर्वात् एतदेव विकल्पः इति उच्यते पूर्वादिभ्यो नवभ्यो वा इति एकशब्दः पूर्वादिभ्यो नवभ्यो वा एकशब्दः एकशब्दस्य विषये अहम् उक्तवान् संख्यायां नित्यम् एकवचनान्तः अर्थान्तरे तु द्विवचन बहुवचने स्तः तत्र एको अन्यार्थे प्रदाने च प्रथमे केवले तथा साधारणे समाने अल्पे संख्यायां च प्रयुज्यते इति एकशब्दस्य अर्थविषये एकः श्लोकः अस्ति संख्यायां यदि भवति चेत् नित्यम् एकवचनान्तः अन्येषु अर्थेषु द्विवचन बहुवचनमपि अस्ति एषः श्लोकः सम्यक् अस्ति अतः एव मया कुत्रचित् स्वीकृतं तदस्ति एकशब्दस्य अर्थविषये एवमस्ति एतद् अग्रिमकक्षायां कुर्मः अग्रिमकक्षायां किमस्ति प्रथमचर्मतया एतावत्पर्यन्तं संशयः अस्ति वा सर्वनामविषये अस्माभिः केवलं केषु शब्देषु कुत्र विकल्पः किम् उच्यते सूत्रेण इत्येव ज्ञातव्यम् अनन्तरं 35 सर्वनामशब्दाः सन्ति तेषां विषये एव ज्ञानं गणे पठितशब्दाः एते एव अस्तु अद्य केचन जनाः नूतनतया प्रविष्टाः तेषाम् अवगमनं कथम् अभवत् इति अहं
न ज्ञातवान्। हरि ओम्। अमृतवल्ली भगिनी, डिड यू अंडरस्टैंड? आम् अवगतम्। अवगतम्। अस्तु अस्तु। शुभरात्रि। येनाक्षरसमां नायमधिगम्य कृष्णं व्याकरणं